स्वस्ति नस्तार्क्ष्यो अरिष्टानेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहदस्वामरुतः कृष्णिर्मातरः सुपञ्चावानो विदधे पूजकमायाः अग्निदेवा मानवः शूरदक्षासो विश्वेनो देवा अवशागमन्यः भद्रं कर्णैः शृणुयाम देवा भद्रं पश्येमाच्छभिर्जत्राः स्थिरैरङ्गे स्तुष्ट्वागुंसस्तनो विद्यसे महिदेवाहितञ्जलायोः शतवीर्नो शरदो यन्ति देवा जरानश्चकराजरसन्दनो नाम पुत्रासो जगति तनो भवन्ति मानो मध्यारीरिखता जुग्रन्तो आदित्यौरादितिरान्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातम् शान्तिरन्तरिक्षगं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिः देवाः शान्ति ब्रह्म शान्तिः सर्वगुण शान्तिः सामे सैव शान्तिः सामा शान्तिरेधि यतो जतः समीहते ततो न अभयं कुरु सन्नः गुरु प्रजाभ्यो भयं नः पशुभ्यः सुशान्तिर्भवतु। ओम श्रीमन्महागणाधिपतये नमः। श्री लक्ष्मी नारायणाभ्यां नमः। उमा महेश्वराभ्यां नमः। वाणी हिरण्यगर्भाभ्यां नमः। सचे पुरंदराभ्यां नमः। मातृपितृ चरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वास्तुदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। सिद्धि बुद्धि सहिताय श्रीमन्महागणाधिपतये नमो नमः। नमस्करोमि। ओम सुमुखश्च एकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूम्रकेतो गणाध्यक्षो बालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्ति। अभीष्टार्थसिद्ध्यर्थं पूजितो यः सुरासुरे सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते। सर्वदा सर्वकार्येषु नास्ति साममङ्गलम् येषां हृदयस्थो भगवान् मङ्गलायस्तनो हरि तदेव लग्नां श्रुतीनां तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते ते स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराय येषामिन्द्रियवरश्यामो जनार्दनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्भवानी निर्मतिर्मम। अनन्याश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं महाम्यहम्। अस्मर्ते सकल कल्याणं भाजनं यत्र जायते पुरुषं तमजं नित्यं व्रजामि शरणं हरिः।
सर्वेष्वारम्भकार्येषु त्रयस्त्रीभुवनेश्वरा देवादिसन्तुना सिद्धिं ब्रह्मेशां जनार्दनः विनायकं ब्रह्माणं ब्रह्म विष्णु महेश्वरा सरस्वती सर्वकार्यार्थसिद्धये नीलाचलनिवासाय नित्याय परमात्मने सुभद्रा प्राणनाथाय जगन्नाथाय नमो नमः। बोले श्री जगन्नाथपुरी भगवान की जय। आप